दशकम् मुप्त्योन्न महाबलिदर्पशमनम् प्रीत्या दैत्यस्तव तनुमहप्रेक्षणात् सर्वथापिमाराध्यन्नजिद्रजयन्नगाद मत् किं ते समभिलषिदं विप्रसूनो वद वित्तं भक्तं भवनमवनीं वापि सर्वं प्रदास्ये तामक्षीणां बलिगिरमुपाकर्ण्यकारुण्यपूर्णोऽप्यस्योत्सेकं शमयितुमना दैत्यवंशं प्रशंसन् भूमिं पादत्रय परिमिदां प्रार्थयामासीध सर्वं देहीति तु निगदिदे कस्य हास्यं न वा स्याद् विश्वेशं मां त्रिपदमिह किं याचसे बालिशस्त्वम् सर्वां भूमिं वृणु किममुनेत्यालप त्वां सदृप्यन् यस्मादर्पा त्रिपदपरिपूर्त्यक्षमक्षेपवादान् बन्धं चासावगमदतदर्होऽपशान्त्ये पादत्रय्यायदि नमुदितो तुष्येदित्युक्तेऽस्मिन् वरद भवदेधादुकामेथतोऽयम् दैत्याचार्यस्तव खलु परीक्षार्थिन प्रेरणार्थम् मामादेयं हरिरयमिति व्यक्तमेवाबभाषे याजत्येवं यदि स भगवान् पूर्णकामोऽस्मि सोऽहम् दास्यामेव स्थिरमिति वदन् काव्यशब्दोऽपि दैत्यः विन्ध्यावल्या निज दयितया दत्तपाद्यायतुभ्यम् चित्रं चित्रं सकलमभि स प्रार्पयतोऽयपूर्वम् निस्सन्देहं दिदिकुलपदौ त्वय्य शेषार्पणं तद्व्याधन्वाने दिव्यं रूपं तव च तदिदं पश्यताम् विश्वभाजामुच्चैरुच्चैरवृधदवधीकृत्य विश्वाण्डपाण्डम् सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दगोविन्द त्वत्पादाग्रं निजपदकदं पुण्डरीकोद्भवोऽसौ कुण्डीतोयैरसिजदपुनाद्यज्जलं विश्वलोकान् हर्षोत्कर्षात् सुबहुनृदे खेजरैरुत्सवेऽस्मिन् फेरीं निघ्नन् भुवनमजरज्जाम्बवान् भक्तिशाली तावद् दैत्यास्त्वनुमतिमृदे भर्तुरारब्धयुत्था देवोपेदैर्भवदनुचरैः सङ्गदाभङ्गमापन् कालात्मायं वसति पुरदो यद्वशात् प्रार्जिता स्मः किं वो युद्धैरिति बलिगिरादेथ पादापुः पाशैर्बद्धं पदगपदिना दैत्यमुच्चैरवादीस्तार्तिकं दिश मम पदं किं न विश्वेश्वरोऽसि पादं मूर्ध्नि प्रणय भगवन्नित्यकम्बं वदन्तम् प्रह्लादस्तं स्वयमुपगदो मानयन्नस्तवित्वाम् दर्पोच्छित्यै विहितमखिलं दैत्यसिथोऽसि पुण्यैर्लोकस्ते स्तु त्रिदिवविजयी वासवत्वं च पश्चाद मत्सायुज्यं भज पुनरित्यन्वगृह्णा बलिं तं विप्रैसन्दानिदमखवर पाहि वाताल एष सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दगोविन्द